केरल राज्यतः संस्कृत प्रचारणाय ये बहिः गतवन्तः अत्र कार्यं कृतवन्तः पुनः भारतम् अपि विहाय विदेशं गतवन्तः बहवः अत्र समागताः सन्ति पुनः संस्कृतस्य कार्यं ये कुर्वन्ति संस्कृतेन ग्रन्थरचनां कुर्वन्ति अत्यन्तं सरलसंस्कृतेन कार्यं कुर्वन्ति लोके इदानीमपि संस्कृतं जीवति इति ये दर्शयन्ति ते एव मम आदरणीयाः ते सर्वदा मया अभिनन्दनीयाः मम अभिनन्दनं न अत्र यत् सञ्जातं तत्सर्वं मम शिष्यसुहृदामेव मया किमपि कर्तुं न शक्यते अहं किं कृतवान् केवलमहम् एतदेव कृतवान् एतेषां प्रोत्साहनं दत्तवान् अनुप्रेरणां दत्तवान् वयं वदामः इन्फ्लुवेन्सिङ्ग् अहं कृतवान् अनुप्रेरणां दत्तवान् मम अनुप्रेरणया प्रेरिताः एते सर्वे किं कृतवन्तः यस्मिन्नवसरे अहं संस्कृतस्य प्रचाराय उद्यतः आसं तस्मिन्नवसरे मां हसितवन्तः सन्ति माम् उपहसितवन्तः सन्ति संस्कृतस्य प्रचारः नैव भविष्यति किमर्थं संस्कृतं मृतमस्ति एवं तर्हि संस्कृतस्य प्रचारः नैव भविष्यति किमर्थं भवान् व्यर्थं यत्नं करोति इति पृष्टवन्तः सन्ति तदानीमपि केचित् महाविद्यालयस्य प्रिन्सिपल् महोदयाः केचित् उक्तवन्तः मम विद्यालये संस्कृतसम्भाषणस्य शिबिरं चालयितुं न कोऽपि आगच्छतु प्रवेशः एव नास्ति मम विद्यालये संस्कृतज्ञाः संस्कृतेन जीवितं प्राप्तवन्तः संस्कृतेन जीविकां प्राप्तवन्तः एतादृशाः उक्तवन्तः मम संस्कृतमहाविद्यालये संस्कृतसम्भाषणशिबिरं चालयितुं न कमपि प्रवेशयिष्यामि तादृशाः अपि सन्ति तस्मिन् अवसरे एते किं कृतवन्तः मम शिष्याः सुहृदः ते किं कृतवन्तः ते सर्वमपि सोढ्वा सकलविधं विघ्नमपि सोढ्वा एवञ्च यत् भवतु तद्भवतु इति विचार्य यत्र संस्कृतस्य प्रवेशः न भविष्यति इति उक्तं तत्रापि प्रवेशं कृत्वा संस्कृतपाठनं कृतवन्तः संस्कृतेन संस्कृतसम्भाषणं संस्कृतेन पाठनं संस्कृतेन सम्भाषणम् एवं सर्वमपि पाठितवन्तः कदाचित् तत्र प्रवर्तने का आसीत् एका बालिका एतादृशमहाविद्यालयं गत्वा एका बालिका यत्र संस्कृतसम्भाषणस्य पाठनार्थं यस्य कस्यापि प्रवेशः न अनुमन्यते इति यत्र उक्तं तत्र मम शिष्या एका बालिका एकस्मिन् अहमपि तत् ज्ञातवान् तत्र गत्वा संस्कृतसम्भाषणशिबिरं चालितवती अतिपुरातनकाले या संस्कृतभाषा जाता सा संस्कृतभाषा एतावत् कालपर्यन्तं जीवन्ती आसीत् ऋग्वेदे ये शब्दाः भवन्ति तान् शब्दान् वयं जानीमः तैः शब्दैः इदानीमपि मलयाळभाषायामपि वयं व्यवहारं कुर्मः परन्तु अन्यत्र का भाषा अस्ति चतुःशतं वर्षम् अतीत्य तिष्ठन्ति का भाषा अस्ति लोके शेक्स्पियर् महोदयस्य आङ्ग्लभाषाम् इदानीम् अवगन्तुं क्लेशः अस्ति शेक्स्पियर् महाभागस्य आङ्ग्लभाषायां यदुच्चारणमासीत् तदेव उच्चारणं सर्वेषां शब्दानाम् इदानीं न तत्र केषाञ्चित् शब्दानां ये अर्थाः आसन् ते अर्थाः इदानीं न स्वामी उक्तवान् परन्तु संस्कृतस्य का स्थितिः इदानीमपि संस्कृतस्य सर्वानपि शब्दान् वयं जानीमः तैः शब्दैः भारते सर्वत्र व्यवहारः तैः संस्कृतशब्दैः एवं च एवं तर्हि पुनः एवमेव न आङ्ग्लानामत्र आङ्ग्लद्वारा पाठनात् पूर्वम् अस्माकं भारतराष्ट्रे सर्वेषां विज्ञानानां ओफ् आल् दि सैन्सस् विज्ञानानां पाठनं संस्कृतेनैव
क्रिस्तोः पश्चात् षोडशशतकपर्यन्तं लोके भारतमेव विज्ञानक्षेत्रे सर्वप्रथमं षोडशशतकपर्यन्तं ये नाम केचिदिह न प्रथयन्त्यवज्ञां जानन्ति ते किमपि तान् प्रति नैष यत्नः संवत्स्यते हि मम कोऽपि समानधर्म कालोह्ययं निरवधिर्विपुला च पृथ्वी एवमेव विश्वसीय मम शिष्यसुहृत् सर्वमपि समर्प्य मम कृते एतस्य पण्डितरत्नस्य माध्यमेन यः धनराशिः मम कृते दत्तः तं धनराशिं संस्कृतप्रचाराय तादृशकार्याय अहं प्रत्यर्पयामि संस्कृतविश्वसंस्कृतप्रतिष्ठानस्य अध्यक्षस्य हस्ते अहं प्रत्यर्पयामि। शुभमस्तु, नमस्कारः, धन्यवादः। पितृस्थानीयः डॉक्टर जी गंगाधरन महोदयः संस्कृतसमाजस्य सारथिः नायकः डॉक्टर जी गंगाधरन महोदयः गंगाधरन महोदयः महोदयाय पंडितरत्न समर्पण कार्यक्रमः सुसंपन्नः कार्यक्रमेऽस्मिन् अध्यक्षपदम् अलंकृतवन्तः डॉक्टर एम पी उन्निकृष्णन महोदयः संस्कृतप्रतिष्ठानस्य राज्य अध्यक्षः कार्यक्रमस्य अस्य उद्घाटनं कृतवन्तः डॉक्टर रामचंद्र जी भट्ट महोदयः कार्यक्रमे अस्मिन् आशंसा भाषणं कृतवन्तः प्रोफेसर तुरवूर विश्वंबरन महोदयः डॉक्टर पीके माधवन महोदयः श्री एआर मोहनन महोदयः संस्कृत भारत्याः अखिल भारतीय मुख्य कार्यदर्शी डॉक्टर पी नंदकुमार महोदयः श्री दौर्बल प्रभाकर शर्मा महोदयः पंडित रत्न पुरस्कारं स्वीकृतवन्तः डॉक्टर जी गंगाधरन महोदयः सर्वेषां कृते सविनयं धन्यवादान् समर्पयामि। एवं अत्र समागताः संस्कृत कुटुंब सदस्याः सर्वेषां कृते पुनः पुनः धन्यवादान् समर्पयित्वा विरमामि। जयतु संस्कृतं, जयतु भारतम्।